क्षत्रस्य नामेरसः क्षत्रस्य योनेरसः इन्द्रस्य वाप्रभ्रमदेत्वयायम् स्वाहा
है स्वाहा पृथिवी मातर्मा शर्मा अहम ताम ज्योतिषद्वसोरन्तर्क्षसद्भूता मे दिषदु ते धर्दुरोणसत् नृषद्वारसद्रोदसद्यो मसदब्जा गोजारदज अदृजारदं बृहद् कियादस्यायो रस्यायोर्मे देहि युङ्गशिवर्चो शिवर्चो मे देहि ओर्जस्योर्जम्मये देहेन्द्रस्य वां बाहो वेर्यकृता उपावाहरा मे श्योनासे सुषदासे क्षत्रस्य योने रसे श्योनामासे दसुषदामासे दक्षत्रस्य योनिमासे द निषसादधृतव्रतो वरोणपत्स्यास्वा साम्राज्याय सुक्रतोः अभिभोरश्चया नामेतास्ते पञ्चदिशः कल्पन्ताम् ब्रह्मज्ञस्त्वं ब्रह्मासि सवितासि सत्यप्रासवो वरोणोऽसि सत्यौजाः इन्द्रोऽसि विशौजा रुद्रेऽसि शिशेवाः प्रियङ्करश्रेयस्कर भूयस्कर इन्द्रस्य वज्रोऽसि तेन मे रध्या अग्न्यः पृथुर्धर्म नस्पतिर्जोषाणो अग्न्यः पृथुर्धर्म नस्पतेः आद्यस्य विषो वेतु स्वाहा स्वाहा कृता सूर्यस्य रश्म्यभरयतध्वग् सजातानां मध्यमेष्ठ्याय सवित्रा प्रासवित्रा सरस्वत्या वाचा तुष्ट्रा रूपे पोष्णा पशुभिरिन्द्रेणास्मे बृहस्पतिना ब्रह्मणा वरुणेनोजसाग्निना तेजसा सोमेनराज्ञा विष्णो न देवतया दशम्यमै यज्ञं विष्णोमाप्णवाने अश्वेभ्यां पच्चस्व सरस्वत्यै पच्चस्वेन्द्राय सूत्रां ने पच्चस्व वायोः पोतः पवित्रेण प्रत्यं सोमो अधे श्रुतः इन्द्रस्य युज्यः सखा कुविदङ्गयवामन्तो यवञ्चिद्यथा दान्त्यन पूर्वं वियोज इहेहेषां कृणुहे भोजनानि य बर्हिष नम उक्तिर्न जग्मोः उपयामगृहेतोऽस्यश्वेभ्यां त्वा सरस्वत्यै स्वेन्द्राय त्वा सुत्राम्णे युवज्ञसुरामामश्विना नमो च असुरेश च विपिपानासो भस्पते इन्द्रं कर्म स्वावतं पुत्रमेव पितरा अश्विनो मेन्द्रावधकाव्यैर्तज्ञसनाभिः यत्सुरामं व्यपेभश्चेभ्य सरस्वते त्वामघवर्णभिष्णक् परिक्षेमामिति वृणीभगं हव्यवाहनमित्याह य एव देवानां तं वृणीत आरुषेयं वृणीते बन्धो रेव नैत्यथो सन्तत्यै परस्तादर्वाचो वृणीते तस्मात् परस्तादर्वाञ्चो मनुष्या अन्पितरो नु प्रपिपते अग्ने महागम् असीत्याह महानिश्येष यदग्निर्ब्राह्मणेत्याह ब्राह्मणोऽश्येष भारतेत्याहैष हि देवेभ्यो हव्यं भरति देवेद्ध इत्याह देवाह्येतमैन्धतमन्विद्ध इत्याह मनुष्येतमुत्तरो देवेभ्य ऐन्धरिषिष्टुत इत्याहर्षयोह्येतमस्तुवन् विप्रानुमदित इत्याह विप्राह्येते यच्छुश्रुवागं सः कपिशस्त इत्याह कयोह्येते यच्छुश्रुवागं सो ब्रह्मसगंशित इत्याह ब्रह्मसगंशितोऽश्येष घृताहवन इत्याह घृताहुतिर्ष्यस्य प्रियतमा प्रणीर्यज्ञानामित्याह प्रणीर्ष्येष यज्ञानागं रथीरध्वरानामित्याह
येष हि देवरथो तूर्तो होतेत्याह नश्येतं कश्चन तरति तूर्निर्हव्यवाडित्याह सर्वज्ञश्येष तरति आस्पात्रं जुहुर्देवानामित्याह जुहुर्श्येष देवानाम् चमसो देवपान इत्याह चमसो श्येष देवपानो रागम् इवाग्ने नेमिर्देवागस्त्वं परिभूरसीत्याह देवान् श्येष परिभूर्यद्ब्रूयादावह देवान् देवयते यजमानायेति भ्रातृयमस्मै जनयेदावह देवान् यजमानायेत्याह यजमानमेवैतेन वर्धयत्यग्निमग्न आवह सोममावहेत्याह देवता एव तद्यथा पूर्वम् उपह्वयत आचाग्ने देवान् वह सुयजा च यजजात वेद इत्याह अग्निमेव तत्सग्ष्यति सोऽस्य सगंषितो देवेभ्यो हव्यं वहत्यग्निर्होतेत्याह अग्निर्वै देवानागं होताय एव देवानागं होता तं वृणीते स्मो वयमित्याह आत्मानमेव सत्त्वङ्गमयति साधुते यजमान देवतेत्याह आशिषमेवैतामाशास्ते यद्ब्रूयाद्यो अग्निगं होतारम् अवृथा इत्यग्निनो भयतो यजमानं परिगृह्णीयात् प्रमायुकः स्यात् यजमानदेवत्या वै जुहुर्भ्रातृव्यदेवत्योपभृद्यद्वे इव ब्रूयात् भ्रातृव्यमस्मै जनयेत् घृतवती मध्वर्यो सृचमास्य स्वेत्याह यजमानमेवैतेन वर्धयति देवायुवमित्याह देवानिश्येषावति विश्ववारामित्याह विश्वज्ञश्येषावतीडामहे देवागम् ईडेण्या अन्नमस्याम नमस्यान् यजाम यज्ञया नित्याः मनुष्या वा ईडेण्याः पितरो नमस्या देवा यज्ञया देवता एव तद्यथा भागं यजति त्रिगस्तृचानन् ब्रूयाद्राजन्यस्य त्रयो वा अन्ये राजन्यात् पुरुषा ब्राह्मणो वैश्यशूद्रस्तानेवास्मा अनुकान् करोति पञ्चदशानुब्रूयाद्राजन्यस्य पञ्चदशो वैराजन्यस्व एवैनग्स्तो मे प्रतिष्ठापयति त्रिष्टुभा परिदध्यादिन्द्रियं वै त्रिष्टुगिन्द्रियकामः खलु वैराजन्यो यजते त्रिष्टुभैवास्मा इन्द्रियं परिगृह्णाति यदि कामयेत ब्रह्मवर्चसमस्त्विति गायत्र्या परिदध्याद्ब्रह्मवर्चसं वै गायत्री ब्रह्मवर्चसमेव भवति सप्तदशानुब्रूयात् वैश्यस्य सप्तदशो वै वैश्यस्व एवैनग्स्तो मे प्रतिष्ठापयति जगत्या परिदध्याज्जागता वै पशवः पशुकामः खलु वै वैश्यो यजत जगत्यैवास्मै पशून् परिगृह्णात्येकविगंशतिमनुब्रूयात् प्रतिष्ठाकामस्यैकविगंशस्तोमानाम् प्रतिष्ठा प्रतिष्ठित्ये चतुर्विगंशतिमनुब्रूयात् ब्रह्मवर्चसकामस्य चतुर्विगंशत्यक्षरा गायत्री गायत्री ब्रह्मवर्चसं गायत्र्यैवास्मै ब्रह्मवर्चसमवरुन्धे त्रिगंशतमनुब्रूयादन्नकामस्य त्रिगंशदक्षरा विराडन्नं विराट् विराजैवास्मा अन्नाद्यमवरुन्धे द्वात्रिगंशतमनुब्रूयात् प्रतिष्ठाकामस्य द्वात्रिगंशदक्षरानुष्टगनुष्टुप्छन्दसां प्रतिष्ठा प्रतिष्ठित्ये षत्रिगंशतमनुब्रूयात् पशुकामस्य षत्रिगंशदक्षरा बृहति बार्हता पशवो बृहत्यैवास्मै पशोनवरुन्धे सर्वाणि छन्दागस्य न ब्रूयात् बहुयाजिनः सर्वाणि वा एतस्य छन्दागस्य वरुद्धानि यो बहुयाज्यपरिमितमनुब्रूयादपरिमितस्यावरुध्यै निवीतं मनुष्याणां प्राचीनावीतं पितॄणामुपवीतं देवानामुपव्ययते देवलक्ष्ममेव तद्गुरुते तिष्ठन्नन्वाह तिष्ठन्निह्याश्रुततरं वदति तिष्ठन्नन्वाह सुवर्गस्य लोकस्याभिजित्या आसीनो यजत्यस्मिन्नेव लोके
प्रतिष्ठति यत्क्रौञ्च मन्वाहासुरं तद्यन् मन्द्रं मानुषं तद्यदन्तरा तत्सदेवमन्तरा नोच्यगं सदेवत्वाय विद्वागंसो वै पाहोतारो भुवन् तस्माद् विधृता अध्वानो भुवन्न पन्थानः समरुक्षन् अन्तर्वेद्यन्यः पादो भवति बहिर्वेद्यन्योथान्वहाध्वनम् विधृत्यै पथामसगं रोहायाथो भूतं चैव भविष्यच्चावरुन्धेथो परिमितं चैवापरिमितं चावरुन्धेथो ग्राम्यागश्चैव पशूनारण्यागश्चावरुन्धेथो देवलोकं चैव मनुष्यलोकं चाभिजयति देवा वै सामिधेनीरनूच्य यज्ञन्नान्वपश्यन् स प्रजापतिस्तूष्णीमाघारमाघारयत् ततो वै देवा यज्ञमन्वपश्यन् यत्तूष्णीमाघारमाघारयति यज्ञस्यानुख्यात्या अथो सामिधेनीरेवाभ्यनक्ति अलूक्षो भवति य एवं वेदाथो तर्पयत्येवैनास्तृप्यति प्रजया पशुभिः य एवं वेद यदेकयाघारयेदेकाम् प्रीणीयात् यद्वाभ्यां द्वे प्रीणीयाद्यतिसृभिरति तद्रेचयेन्मनसाघारयति मनसा ह्यना आप्तमाप्यते तिर्यञ्च माघारयत्यछं बट्कारं वाक्च मनश्चार्तीयेता महं देवेभ्यो हव्यं वहामीति वागब्रवीदहं देवेभ्य इति मनस्तौ प्रजापतिं प्रश्नमैतागंसो अब्रवीत् प्रजापतिर्दूतीरेव त्वं मनसोऽसि यद्धि मनसाध्यायति तद्वाचा वदतीति तत्खलु तुभ्यं न वाचा जुहवन्नित्यब्रवीत् तस्मान् मनसा प्रजापतये जुह्वति मन इव हि प्रजापतिः प्रजापते प्राप्त्यै परिधीन् सम्मार्ष्टि पुनात्येवैनान्त्रिर्मध्यमन्त्रयो वै प्राणाः प्राणानेवाभिजयति त्रिर्दक्षिणार्ध्यन्त्रय इमे लोका इमानेव लोकानभिजयति त्रिरुत्तरार्ध्यन्त्रयो वै देवयानाः पन्थानस्तानेवाभिजयति त्रिरूपवाजयति त्रयो वै देवलोका देवलोकानेवाभिजयति द्वादश सम्पद्यन्ते द्वादशमासाः संवत्सरः संवत्सरमेव प्रीणात्यथो संवत्सरमेवास्मा उपदधाति सुवर्गस्य लोकस्य समष्ट्या आघारमाघारयति तिर इव वै सुवर्गो लोकः सुवर्गमेवास्मै लोकं प्ररोचयत्युर्जुमाघारयति ऋजुरिव हि प्राणः सन्ततमाघारयति प्राणानामन्नाद्यस्य सन्तत्यै अथो रक्षसामपहत्यैयं कामयेत प्रमायुकस्यादिति जिह्मन्तस्याघारयेत् प्राणमेवास्माज्जिह्मन्नयति ताजक् प्रमीयते शिरो वा एतद्यज्ञस्य यदाघार आत्मा ध्रुवाघारमाघार्य ध्रुवागं समनक्त्यात्मन्नेव यज्ञस्य शिरः प्रतिदधाति अग्निर्देवाना अन्दूत आसीद्दैव्योऽसुराणाम् तौ प्रजापतिं प्रश्नमैतागं स प्रजापतिः ब्राह्मणमब्रवीदेतद्विब्रूहीत्याश्रावयेतीदं देवाश्रुनुतेति वावतदब्रवीदग्निर्देवो होतेति य एव देवानान्तमवृणीत ततो देवा अभवन् परासुराः यस्यैवं विदुषः प्रवरं प्रवृणते भवत्यात्मना परास्य भ्रातृव्यो भवति यद्ब्राह्मणश्चाब्राह्मणश्च प्रश्न्यमेयाता अम्ब्राह्मणायाधिब्रूयात् यद्ब्राह्मणायाध्याहात्मनेध्याः यद्ब्राह्मणं पराहात्मानं पराः तस्मात् ब्राह्मणो न परोच्यः आयुष्ट आयुर्द अग्न आप्यायस्वसन्तेव ते हेड उदुत्तमम् प्रणो देव्या नो दिवोऽग्ना विष्णु अग्ना विष्णु इमं मे वरुण तत्त्वायाम्युदुत्यं चित्रम् अपान्नपादाश्यस्थादुपस्थं जिह्मानामूर्ध्वो विद्युतं वसानः तस्य ज्येष्ठं महिमानं वहन्तीः हिरण्यवर्णाः पर्यन्ति यह्वीः समन्यायन्त्युपयन्त्यन्याः समानपूर्वन्नद्यः पृणन्ति
तमोशुचिगुं शुचयो दिदिवागं समपान्नपात परितस्थुरापह तमस्मे राजुपतयो युवानं परमृज्यमानाः परियन्त्यापह सशुक्रेण शिक्वनारेव दग्धिर्दीदाया निद्भघृतनिर्निगप्सु इन्द्रावरुणयोरहगं सम्राजोरव आवृणे थानो मृडात ईदृशे इन्द्रावरुणा युवमद्भरायन विषेजनाय महिशर्म यच्छतम् दीर्घप्रयज्युमति यो वनुष्यति वयञ्जयेम पृतनासु दूढ्यः आनो मित्रावरुणा प्रबाहवा त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडोव यासिसीष्ठाः यजिष्ठो वह्नितमश्शोषुचानो विश्वाद्वेदागंसि प्रमुग्ध्यस्मत् सत्वन्नो अग्ने वमो भवोति नेदिष्टो अस्य उषसो व्युष्टौ अवयक्ष्वनो वरुणगम्ररानो वीहिमृडीकगं सुहवो एधि प्रप्रायमग्निर्भरतस्य शृण्वे वियत्सूर्यो न रोचते बृहद्भाः अभियः पूर्वं पृतनासु तस्थौ दीदाय दैव्यो अतिथिः शिवो नः प्रतेयक्षिप्रत इयर्मिमन्मभुवो यथा वन्द्यो नो हवेषु धन्वन्निव प्रपासि त्वमग्न इयक्षवे पूरवे ए प्रत्नराजन् पिपाजसा विज्योतिषा सत्त्वमग्ने प्रतीके न प्रत्योषयातु धान्यः वृक्षयेषु दीद्यत् तगं सुप्रतीकगं सुदृशग्स्वञ्चम विद्वागं सो विदुष्टरगं सपेम स यक्षद्विश्वा वयुनानि विद्वान् प्रहव्यमग्निरमृतेषु वोचत् अगं होमुचे विवेशयन्म विन इन्द्रेन्द्रक्षत्रमिन्द्रियाणि शतक्रतोऽनुते दायी ॐ समिधो यजति वसन्तमेवर्तो नाम वरुन्धे तनूनपातं यजति ग्रीष्ममेवावरुन्ध इडो यजति वर्षा एवावरुन्धे बर्हिर्यजति शरदमेवावरुन्धे स्वाहाकृतं यजति हेमन्तमेवावरुन्धे तस्मात् स्वाहाकृता हेमन्पशवो वसीदन्ति समिधो यजत्युषस एव देवता नाम वरुन्धे तनूनपातं यजति यज्ञमेवावरुन्धे इडो यजति पशूनेवावरुन्धे बर्हिर्यजति प्रजामेवावरुन्धे समानयत उपभृतस्ते जो वा आज्यं प्रजा बर्हिः प्रजास्वेव तेजो दधाति स्वाहाकारं यजति वाचमेवावरुन्धे दश सम्पद्यन्ते दशाक्षरा विराडन्नं विराट् विराजैवान्नाद्यमवरुन्धे समिधो यजत्यस्मिन्नेव लोके प्रतितिष्ठति तनूनपातं यजति यज्ञ एवान्तरिक्षे प्रतितिष्ठति इडो यजति पशुष्वेव प्रतितिष्ठति बर्हिर्यजति य एव देवयानाः पन्थानस्तेष्वेव प्रतितिष्ठति स्वाहाकारं यजति सुवर्ग एव लोके प्रतितिष्ठति एतावन्तो वै देवलोकास्तेष्वेव यथा पूर्वं प्रतितिष्ठति देवासुरा एषु लोकेष्वस्पर्धन्ता ते देवाः प्रयाजैरेभ्यो लोकेभ्यो सुरान् प्राणुदन्त तत्प्रयाजानां प्रयाजत्वं यस्यैवं विदुषः प्रयाजा इज्यन्ते प्रैभ्यो लोकेभ्यो भ्रातृव्यान्नुदते भिक्रामञ्जुहोत्यभिजित्यै यो वै प्रयाजानां मिथुनं वेद प्रजया पशुभिर्मिथुनैर्जायते समिधो बह्वीरिव यजति तनूनपातमेकमिव मिथुनं तदिडो बह्वीरिव यजति बर्हिरेकमिव मिथुनं तदेतद्वै प्रयाजानां मिथुनं य एवं वेद प्रजया पशुभिर्मिथुनैर्जायते देवानां वा अनिष्टा देवता आसन्नथासुरा यज्ञमजिघागुंसन् ते देवा गायत्रीं व्यौहन् पञ्चाक्षराणि प्राचीनानि त्रीणि प्रतीचीनानि ततो वर्म यज्ञाया भवद्वर्म यजमानाय यत्प्रयाजानो याजा इज्यन्ते वर्मैव तद्यज्ञाय क्रियते वर्म यजमानाय भ्रातृव्याभिभूत्यैतस्माद्वरूथम् पुरस्ताद्वर्षीयः पश्चाद्ध्रसीयः देवा वै पुरारक्षोऽभ्य इति स्वाहाकारेण प्रयाजेषु
यज्ञगं सग्स्थाप्यमपश्यन्तग् स्वाहाकारेण प्रयाजेषु समस्थापयन्विवा एतद्यज्ञं छिन्दन्ति यत्स्वाहाकारेण प्रयाजेषु सग्स्थापयन्ति प्रयाजा निष्ट्वा हवीगिष्यभिघारयति यज्ञस्य सन्तत्या अथो हविरेवाकरथो यथा पूर्वमुपैति पिता वै प्रयाजाः प्रजानो याजा यत्प्रयाजा निष्ट्वा हवीगिष्यभिघारयति पितैव तत्पुत्रेण साधारणं कुरुते तस्मादाहुः यश्चैवं वेद यश्च न कथा पुत्रस्य केवलं कथा साधारणं पितुरित्यस्कन्नमेव तद्यत्प्रयाजेष्विष्टेषु स्कन्दति गायत्र्येव तेन गर्भं धत्ते सा प्रजां पशून् यजमाना यत्प्रजनयति चक्षुषी वा एते यज्ञस्य यदाज्यभागौ यजति चक्षुषी एव तत् यज्ञस्य प्रतिदधाति पूर्वार्धे जुहोति तस्मात् पूर्वार्धे चक्षुषी प्रबाहुज्जुहो तस्मात् प्रबाहुक्चक्षुषी देवलोकं वा अग्निना यजमानो नु पश्यति पितृलोकगं सोमेनोत्तरार्धे अग्नये जुहोति दक्षिणार्धे सोमायैवमिव हीमौ लोकावनयोर्लोकयोरनुख्यात्यै राजानौ वा एतौ देवतानां यदग्निशोमावन्तरा देवता इज्येते देवतानां विधृत्यै तस्माद्राज्ञा मनुष्या विधृताः ब्रह्मवादिनो वदन्ति किं तद्यज्ञे यजमानः कुरुते ये नान्यतो दतश्च पशून् दाधारो भयतो दतश्चेति ऋचमनोच्याज्यभागस्त्यजुषाणेन यजति ते नान्यतो दतो दाधारर्च मनोच्य हविषर्चा यजति तेनो भयतो दतो दाधार मूर्धन्वति पुरो नु वाक्या भवति मूर्धानमेवैनगं समानानां करोति नियुत्वत्या यजति भ्रातृव्यस्यैव पशून् नियुवते केशिनगं हदार्भ्यं केशी सात्यकामिरुवाच सप्तपदान्ते शक्वरीगश्वो यज्ञे प्रयोक्तासे यस्यै वीर्येण प्रजातान् भ्रातृव्यान्नुदेय प्रतिजनिष्यमानानिति प्रैव जातान् नियुत्वत्या यजति भ्रातृव्यस्यैव पशून्नियुवते केशिनगं हदार्भ्यं केशी सात्यकामिरुवाच सप्तपदान्ते शक्वरीगश्वो यज्ञे प्रयोक्तासे यस्यै वीर्येण प्रजातान् भ्रातृव्यान्नुदते प्रतिजनिष्यमानान् यस्यै वीर्येणोभयोर्लोकयोर्ज्योतिर्धत्ते यस्यै वीर्येण पूर्वार्धेन नद्वा भुनति जघनार्धेन धेनुरिति पुरस्ताल्लक्ष्मा पुरोनु वाक्या भवति जातानेव भ्रातृव्यान् प्रनुदत उपरिष्टाल्लक्ष्मा याज्या जनिष्यमानानेव प्रतिनुदते पुरस्ताल्लक्ष्मा पुरोनु वाक्या भवत्यस्मिन्नेव लोके ज्योतिर्धत्ते उपरिष्टाल्लक्ष्मा याज्यामुष्मिन्नेव लोके ज्योतिर्धत्ते ज्योतिष्मन्ता वस्मा इमौ लोकौ भवतो य एवं वेद पुरस्ताल्लक्ष्मा पुरोनु वाक्या भवति तस्मात् पूर्वार्धेन नद्वान् भुनक्युपरिष्टाल्लक्ष्मा याज्या तस्माज्जघनार्धेन धेनुर्य एवं वेद भुङ्क्त एनमेतौ वज्र आज्यं वज्र आज्यभागौ वज्रो वषट्कारस्त्रिवृतमेव वज्रगं संभृत्य भ्रातृव्या यप्रहरत्यछम्बट्कारमपगूर्त्य वषट्करोति स्तृत्यै गायत्री पुरोनु वाक्या भवति त्रिष्टुग्याज्या ब्रह्मन्नेव क्षत्रमन्वारं भजति तस्मात् ब्राह्मणो मुख्यो मुख्यो भवति य एवं वेद प्रैवैनं पुरोनु वाक्ययाः प्रणयति याज्यया गमयति वषट्कारेणैवैनं पुरोनु वाक्यया दत्ते प्रयच्छति याज्य
प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्संभूतं भूतं चित्रकेतुः प्रभानाभान् संभान् ज्योतिष्माग्स्तेजस्वानातपग्स्तपन्नभि तपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः Thank you.
अवर्षत्येवमवारमित्युपरिष्टादभ्यज्याधस्तादुपानक्ति सुवर्गस्य लोकस्य समष्ट्यै सत्पाणि कपाला अन्यभिप्रथयति तावतः पुरोडाशा नमुष्मिन् लोके भिजयति यो विदग्धः स नैरृतो यो श्रुतः स रौद्रः यश्रुतः स सदेवस्तस्मादविदहता श्रुतं कृत्यः सदेवत्वाय भस्म नाभिवासयति तस्मागुंसेनास्थिच्छन्नं वेदेनाभिवासयति तस्मात् केशैश्शिरश्छन्नं प्रच्युतं वा एतदस्माल्लोकादगतं देवलोकं यच्छ्रुतं हविरनभिघारितमभिघार्योद्वासयति देवत्रैवैनद्गमयति यद्येकं कपालं नश्येदेको मासः संवत्सरस्यानवे तस्यादथ यजमानः प्रमीयेत यद्वे नश्येत द्वौ मासौ संवत्सरस्यानवेतौ स्यातामथ यजमानः प्रमीयेत सङ्ख्यायोद्वासयति यजमानस्य गोपीथाय यदि नश्येदाश्विनन्द्विकपालं नर्पपेत् या वा पृथिव्यमेककपालमश्विनौ वै देवानां भिषजौताभ्यामेवास्मै भेषजं करोति या वा पृथिव्य एककपालो भवत्यनयोर्वा एतन्नश्यति यन्नश्यत्यनयोरेवैनद्विन्दति प्रतिष्ठित्यै देवस्य त्वा सवितुः प्रसव इति स्फ्यमादत्ते प्रसूत्या अश्विनोर्बाहुभ्यामित्या अश्विनौ हि देवानामध्वर्यू आस्ता पूष्णो हस्ताभ्यामित्याहयत्यै शतभृष्टिरसि वानस्पत्यो द्विशतो वध इत्याह वज्रमेव तत्सगृष्यति भ्रातृयाय प्रहरिष्यन्स्तम्भयजुर्हरति एतावती वै पृथिवी यावती वेदिः तस्या एतावत एव भ्रातृव्यन्निर्भजति तस्मान्नाभागं निर्भजन्ति त्रिर्हरति त्रय इमे लोका एभ्य एवैनल्लोकेभ्यो निर्भजति तूष्णीं चतुर्थगं हरत्यपरिमिता देवैनन्निर्भजत्युद्धन्ति यदेवास्य अमेध्यम् ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठते ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्म्यै प्रचोदयात् स्वाहा प्रयच्छ प्रयच्छ